इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झाः। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य कुवैत देशस्य अमीर शेख मेशल अल अहमद अल जाबर अल सबाह इत्येतैः सह मेलनं विहितवान्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य त्रिपुरायाः धलाई जनपदे हादुक्याउ स्थिते ब्रू जनजातीय जनानां पुनर्वास क्षेत्रम् उपगतः। भारतेन जर्मनी देशस्य मैग्डेबर्ग नगरे दुरापादितम् आक्रमणं निन्दितम्। अस्मिन् आक्रमणे 5 जनानां मृत्युः अभवत्। पञ्जाबे गतसायं चण्डीगढं निकषा मोहाली इत्यत्र एकस्य त्रितलयुतस्य भवनस्य विध्वंसेन जनद्वयं मृत्युमुपगतम्। अपि च क्रीडावार्तासु भारतीय महिला कनीय दलं T20 एशिया कप प्रतिस्पर्धायां प्रबल विजयेन उपाधिं प्राप्य इतिहासं कीर्तयामास। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अब्रवीत् यत् भारत कुवैत देशयोर्मध्ये इतिहासस्य संस्कृतेः परस्पर सम्मानस्य च मूलभूताः बहुपक्षीय सम्बन्धाः सन्ति। एकस्मिन् कुवैत वार्ता संस्थायाः कुनायाः साक्षात्कारे वार्तालापं कुर्वन् श्रीमोदी अवोचत् यत् ऊर्जायाः व्यापारस्य निवेशस्य च क्षेत्रे दृढसम्बन्धः विस्तारितः। सः अवोचत् यत् व्यापारः वाणिज्यः च द्विपाक्षिक सम्बन्धस्य महत्वपूर्ण स्तम्भौ स्तः। ऊर्जा सहभागित्वेन द्विपाक्षिक व्यापारे अद्वितीयं मूल्यं संवर्धितम् इति प्रधानमन्त्री अवदत्। सः न्यगदत् यत् औषध निर्माण क्षेत्रे, स्वास्थ्य क्षेत्रे, प्रौद्योगिकी क्षेत्रे, प्रविधि क्षेत्रे, नवान्वेषण क्षेत्रे, वस्त्र क्षेत्रे च द्विपाक्षिक सहयोगस्य विस्तारस्य महती संभावना अस्ति। श्रीमोदी अवदत् यत् जीवन्त भारतीय प्रवासिनः मैत्रीम् इतोपि सुदृढं कुर्वन्तः सन्ति। भारतस्य मृदुशक्तिः तस्य वैश्विक प्रसारं कथं प्रभावयितुं शक्नोति इति प्रश्नस्य प्रत्युत्तरे प्रधानमन्त्री अवोचत् यत् भारतस्य सभ्यतायाः, लोकाचारः, परम्परा च तस्य मृदुशक्तेः आधारः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य कुवैत देशस्य अमीर शेख मेशल अल अहमद अल जाबर अल सबाह इत्येतैः सह मेलनं विहितवान्। ते फार्मास्यूटिकल्स्, IT, फिनटेक, इंफ्रास्ट्रक्चर, सुरक्षा इत्यादिषु प्रमुखेषु क्षेत्रेषु सहकारस्य विषये चर्चां कृतवन्तः। एकस्मिन् सामाजिक अन्तर्जालीय पटले श्रीमोदी अवोचत् यत् भारत कुवैत देशयोर द्विपाक्षिक सहभागित्वं सामरिकरूपेण वर्धितम् अस्ति। सः आशां प्रकटितवान् यत् आगामिषु कालेषु मैत्री इतोपि वर्धिता भविष्यति इति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य त्रिपुरायाः धलाई जनपदे हादुक्याउ स्थिते ब्रू जनजातीय जनानां पुनर्वास क्षेत्रम् उपगतः। ब्रू जनैः सह संवादे गृहमन्त्रिणा आश्वासनं दत्तं यत् एतेषां जनानां पार्श्वे आयुष्मान भारत प्रपत्रं नास्ति। तेभ्यः शीघ्रं प्रपत्राणि दास्यन्ते। तेन जनेभ्यः प्रोदीरितं यत् देशे प्राशासनिकेषु श्रेणीबद्धेषु निजी चिकित्सालयेषु च उपचाराय एकस्मै परिवाराय प्रतिवर्षं 5 लाख रूप्यकाणि प्रदास्यन्ते। गृहमन्त्रिणा युलानः कौशल विकास प्रशिक्षणं प्राप्य नैजं व्यवसायं प्रारब्धुम् अध्यर्थितम्। अमुना जीवने समृद्धिं प्राप्तये युवभ्यः शिक्षा ग्रहणस्य आग्रहः कृतः। अवधेयं यत् गृहमन्त्री त्रिपुरायाः 3 दिवसीय यात्रायां वर्तते। भारतेन जर्मनी देशस्य मैग्डेबर्ग नगरे दुरापादितम् आक्रमणं निन्दितम्। अस्मिन् आक्रमणे 5 जनानां मृत्युः अभवत्। 200 जनाश्च व्रणिताः। व्रणितेषु 7 भारतीय नागरिकाः अपि सम्मिलिताः सन्ति। जर्मनी स्थितं भारतीय दूतावासः व्रणितानां सम्पर्के अस्ति। इयं घटना शुक्रवासरे सायं तदा अभवत् यदा एकं कारयानं सम्मर्दयुते क्रिसमस आपणे प्रविष्टम्।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। पंजाबे गतसायं चण्डीगढं निकषा मोहाली इत्यत्र एकस्य त्रितलयुतस्य भवनस्य विध्वंसेन जनद्वयं मृत्युमुपगतम्। मोहाली क्षेत्रस्य उपायुक्तेन विराज तिग्डे इत्यनेन अस्माकं संवाददात्रे प्रोक्तं यत् गतसायं कालादेव साहाय्योद्धारकार्यं प्रवर्तते। तेन जनाः सहयोगाय अध्यर्थिताः, येन साहाय्योद्धारकार्यं शीघ्रं भवेत्। अस्यां घटनायाम् इदानीमपि न्यूनातिन्यूनं 15 जनाः इतोऽपि भग्नावेशे वर्तन्ते इति आशंक्यते। भारतीय ऋतुविज्ञान विभागेन अद्य हिमाचल, जम्मू कश्मीर, लद्दाख, गिलगित, बाल्टिस्तान, मुजफ्फराबादस्य च केषुचित् क्षेत्रेषु शैत्यतरङ्गस्य पूर्वानुमानं कृतम्। भारतीय ऋतुविज्ञान विभागस्यानुसारम् अद्य ओडिसा राज्ये, उपहिमालयी पश्चिमबंग क्षेत्रे, सिक्किम राज्ये, मणिपुरे च रात्रौ प्रातःकाले च धूमिका भवितुम् अर्हति। दिल्ली NCR क्षेत्रे आगामि दिवसेषु सायंकाले रात्रौ च धूमाच्छादः अल्पधूमिका भवितुम् अर्हति इति ऋतुविभागेन संसूचितम्। महाराष्ट्रे मन्त्रिभ्यः विभागाबण्टनं सञ्जातम्। मुख्यमन्त्रिणा देवेन्द्र फडणवीसेन गृहमन्त्रालयः, ऊर्जा, विधि न्यायपालिका, सार्वजनिक प्रशासनं, सूचना प्रसार विभागश्च स्वस्य पार्श्वे संरक्षिताः। शिवसेना नेत्रे उपमुख्यमन्त्रिणे एकनाथ शिंदे इत्यस्मै नागर विकास आवास लोक सेवा विभागश्च प्रदत्ताः। राष्ट्रवादी कांग्रेस दलस्य नेत्रे उपमुख्यमन्त्रिणे अजित पवाराय आबकारी वित्त योजना मन्त्रालयाः प्रदत्ताः। भाजपा दलस्य प्रदेशाध्यक्षाय चन्द्रशेखर बावनकुले इत्यसौ राजस्व मन्त्रिपदं प्रदत्तम्। भाजपेति दलस्य राधाकृष्ण विखे पाटिलाय जल संसाधन विभागः, चन्द्रकान्त पाटिलाय उच्च शिक्षा अथ च प्रौद्योगिकी शिक्षा मन्त्रालयः, गिरीश महाजनाय जल संसाधन मन्त्रालयः, NCP दलस्य हसन मुशर्रफ इत्यस्मै च चिकित्सा शिक्षा मन्त्रालयः प्रदत्ताः। उपराष्ट्रपतिः जगदीप धनखड़ः अवोचत् यत् कृषिः ग्रामीण विकासस्य धुरी अस्ति। यावत् ग्रामीण परिदृश्यं नैव परिवर्तयिष्यते तावत् देशः विकसितं नैव भवितुं शक्नोति। अद्य राजधान्यां नवदिल्ल्यां ऐषमः चौधरी चरण सिंह पुरस्कार विजेतृभिः सह संवादे श्री धनखड़ वर्येण उक्तं यत् ग्रामीण अर्थव्यवस्था केवलं तदैव संवर्धयिष्यते यदा कृषकाः तेषां कुटुम्बिनश्च विपण मूल्य संवर्धने संलग्नाः स्युः, संकुलं च आत्मनिर्भराः भवन्तु। उपराष्ट्रपतिना ग्रामीण विकासं, कृषकाणां कल्याणं, समावेशी विकासं च प्रति चौधरी चरण सिंहस्य अथक समर्पणं संस्मृत्य तस्य असाधारण रिक्तस्य प्रशंसा कृता। भारतस्य आर्थिक स्थितेः उल्लेखं विदधता श्री धनखड़ वर्यः अवोचत् यत् भारतं सम्प्रति जगतः पञ्चमी सर्वतो बृहत् अर्थव्यवस्था वर्तते। जापानं, जर्मनीं च पश्चीकृत्य तृतीया सर्वतो बृहत् अर्थव्यवस्था भवितुं मार्गे अग्रसरः वर्तते। प्रधानमन्त्री नरेन्द्र मोदी रविचन्द्रन अश्विन इत्यस्मै भावपूर्णं मुक्तपत्रम् अलिखत्। क्रिकेट क्रीडायाम् अथ देशे च तस्य अनुकरणीय योगदानाय धन्यवादं च अयच्छत्। प्रसिद्धः ऑफ स्पिनर डिसेम्बर मासस्य 18 दिनाङ्के अन्ताराष्ट्रिय क्रिकेट क्रीडातः निवृत्तिं घोषितवान्। बॉर्डर गावस्कर ट्रॉफी क्रीडायाः मध्यभागे अश्विनः आकस्मिक निवृत्तिः सम्पूर्णे विश्वे क्रिकेट प्रशंसकेभ्यः आघातम् अजनयत्। भारतीय महिला कनीय दलं सम्पूर्णे 6 दल प्रतियोगितायाम् अपराजितं भूत्वा प्रबल विजयेन उपाधिं प्राप्य इतिहासं कीर्तयामास। मलेशिया देशस्य कौलालम्पुरं नगरे अन्तिमस्पर्धायां बांग्लादेश दलं 41 अंकेन पराजय भारतीय दलं विजयत्वेन वर्तते। इति